भवतः नाम किम्? आगच्छतु। किम् आवश्यकम्? एतस्य कूष्माण्डस्य 1 किलो परिमितस्य कति रूप्यकाणि? तस्य किलो परिमितस्य 8 रूप्यकाणि। अर्ध किलो परिमितम् आलुमं ददातु। कूष्माण्डः मास्तु वा? किलोद्वयमितं कूष्माण्डं 1 किलो परिमितं गृञ्जनकम् अर्ध किलो महामरीचिकाञ्च दत्तु। वृन्ताकम् अपि 1 किलो परिमितम्। विण्डीनकानि नष्टानि खलु? उत्तमानि न आनीतवान् किम्? उत्तमानि विण्डीनकानि स्यूते एव सन्ति। आवश्यकं किम्? किलोमात्र परिमितं ददातु। आहत्य कति रूप्यकाणि इति वदतु शीघ्रं गन्तव्यम्। आहत्य 75 रूप्यकाणि। कार्वेल्लं मास्तु वा? तिक्तम् इत्यतः कार्वेल्लं मम गृहे न खादन्ति। पर्याप्तम्। अस्मिन् स्यूते सर्वाणि स्थापयतु। धनं स्वीकरोतु। परिपर्तः नास्ति किम्? अस्तु स्वीकरोतु।